प्रिय भक्तों, जिस भी भक्त ने आज तक सूर्य देव की उपासना और उनके मंत्रों का जाप किया है, उसे हमेशा सुख ही प्राप्त हुआ है और उसकी सभी मनचाही इच्छाएं पूरी हुई हैं। इसलिए प्यारे भक्तों, आज हम आपको सूर्य देव का एक ऐसा मंत्र बताने जा रहे हैं जिस मंत्र के नियमित 108 बार जाप करने से जीवन के सभी आर्थिक संकट समाप्त हो जाते हैं और धन, सफलता, संतान सुख, कर्ज और मुक्ति और विजय प्राप्त होती है। इसलिए प्यारे भक्तों, आप इस मंत्र का जाप अवश्य करें और नियमित 108 बार करें। इस मंत्र के जाप करने से व्यापार में वृद्धि और अपार लाभ होता है। सूर्य देव की कृपा से नौकरी में प्रमोशन और तरक्की मिलती है। सभी बाधाएं दूर होकर नए अवसर प्राप्त होते हैं, साथ ही अथाह धन की प्राप्ति होती है। बस आपको सूर्य देव के मंत्र का जाप और उनकी पूजा अर्चना करनी है। ऐसा करने से आपका जीवन सुखमय हो जाएगा और आपकी मनोकामना पूर्ण होगी। और यदि आप सूर्य देव का आशीर्वाद प्राप्त करना चाहते हैं तो इस वीडियो को लाइक और चैनल को सब्सक्राइब जरूर कर दीजिए और कमेंट बॉक्स में जय सूर्य देव अवश्य लिख दीजिए। तो चलिए भक्तों, मंत्र का जाप करना प्रारंभ करते हैं। ओम सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय नमः। सर्व सौभाग्यं देहि मे स्वाहा। ॐ सूर्य नारायणाय। सर्वसौभाग्यं देहि मे स्वाहा। ॐ सूर्यनारायणाय नमः। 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 सर्वसौभाग्यं देहि मे स्वाहा।